ॐ श्रीमन्महागणाधिपतये नमः। ॐ श्री शारदा सरस्वत्यै नमः। ॐ श्री पुराणपुरुषोत्तमाय नमः। ॐ नमो भगवते वासुदेवाय। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिता। तदा जय जया रावो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुः शङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वरा सप्ताहजन्योऽद्य विलोकितो मया मूढासठा ये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलो पवित्रम् अघोघविध्वंसकरं तथैव कथासमानां भूरि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमारा ऊचुः ये मानवा पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गकाः क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताहयज्ञेन कलो पुनन्ति ते सत्येन हीना पितृमातृदूषकास्तृष्णाकुलाश्चाश्रमधर्मवर्जिता ये दाम्भिका मत्सरिणोऽपि हिंसका सप्ताहयज्ञेन कलो पुनन्ति ते पञ्चोग्रपापाश्चलछद्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलो पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाहटेन ये परस्वपुष्टा मलिना दुराशया सप्ताहयज्ञेन कलो पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वमभूत्पत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्परा आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रोतस्मार्तेषु निष्णातो द्वितीय इव भास्कर भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्यो रममाणयो अर्थाकामास्तयोरासन्न सुखाय गृहादिकम् पश्चाद्धर्मा समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा स द्विजो दुःखात् गृहं त्यक्त्वा वनं गता मध्याह्ने तृषितो जातस्तडागं समुपेयिवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकम् नत्वा च पादयोस्तस्य निःश्वसन् संस्थिता पुरः यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्ता बलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् ब्राह्मण उवाच किं ब्रवीमिऋषे दुःखं पूर्वपापेन सञ्चितं मदीया पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवा द्विजातया
प्रजा दुःखेन शून्योऽहं प्राणास्त्यक्तुमिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं च न पत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनो सा वन्द्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्द्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भागस्यानपत्यस्य किमतो जीवितेन मे इत्युक्त्वा स रुरोधोच्चैस्तत्पार्श्वं दुःखपीडिता तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालाञ्च वाचयामास योगवान् सर्वं ज्ञात्वा यते पश्चाद्विप्रमुचे सविस्तरं यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गति विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्रमया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधिक तव पुत्रो नैव च सन्तते सगरो दुःखमवापाङ्गः पुरा तथा रे मुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखम् ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत्यजाम्यहं प्राणास्त्वदग्रे शोकमूर्छितः पुत्रादि सुखहीनोऽयं सन्न्यासा शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्र समन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधना चित्रकेतुर्गतः कष्टं विधिलेख विमार्जनात् न यास्यसि सुखं पुत्राद्यथा दैवहतोद्यमा अतो हठेन युक्तोऽसि यर्थिनं किं वदाम्यहम् तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानमेकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोति निर्मला एवमुक्त्वा ययो योगी विप्रस्तु गृहमागतः पत्न्या पाणोफलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्यग्रे च रुरोधः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भस्यात् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवाद्घाटी व्रजेत् ग्रामे पलायेत् गर्भिणी कथं शुकवन्निवशेत् गर्भस्थं कुक्षे कथमुत्सृजेत् तिर्यक् चेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहेत् मन्दायां मयि सर्वस्वं ननान्दासंहरेत्तदा सत्यशौचादिनियमो दुराराध्यः सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखिनी चेति मे मति एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति तयेरितम् एकदा भगिनी तस्यास्तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महती हि मे दुर्बला तेन दुःखेन यनुजे करवाणि किं सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत्कालं स गर्भेव गुप्ता तिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यच्छ सति दास्यति बालकं षाण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलमर्पय धेन्वे त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्रीष्वभावता अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्दुलीं ददौ तया च कथितं भर्त्रे प्रसूत सुखमर्भक लोकस्य सुखमुत्पन्नमात्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्र घोषो भूत्तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकम् मत्स्वशुश्च प्रसूताया मृतो बालस्तु वर्तते कामाकार्यगृहे रक्ष सातीर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनो सुषुवेर्भकं
सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जना सर्वे दिदृक्षार्थं समागता भाग्योदयोऽधुना जाता आत्मदेवस्य पश्यता धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गता गोकर्णं तु सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातौ तरुणौ तनया उभौ गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखला स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धिता दुष्परिग्रहकर्ता च शवहस्तेन भोजनं चौरः सर्वजनद्वेषी परवेश्म प्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत् हिंसका शस्त्रधारी च दीनान् धानां प्रपीडका चाण्डालाभिरतो नित्यं पाशहस्ता स्वसङ्गता तेन वेश्याकुसङ्गेन पित्रं वित्तं तु नाशितम् एकदा पितरौताड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायका क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणास्त्यजामि दुःखेन हा कष्टं मम संस्थितम् तदानीं तु समागत्य गोकर्णो ज्ञानसंयुता बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहका सुतः कस्य धनं कस्य स्नेहवाञ्ज्वलते निशम् न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गते निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहं शठः कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहेऽस्तिमांशरुधिरे विमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भव भक्तिनिष्ठा धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्य साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवा कथा रसमहो नितरां पिबत्वम् एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गत षष्टिवर्षा युक्तो हरेरनुदिनं परिचर्ययासो श्रीकृष्णमापनियतं दशमस्य पाठात्। ओम जय जय श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोपारायणः। ओम नमो भगवते वासुदेवाय।